श्रीधनलक्ष्मीस्तोत्रम् श्रीधनरा उवाच देवीदेवमुपागनं या नीलकणङ्कणं मम प्रियम् कृपया पार्वती प्राहाशङ्करं श्री श्रीदेव्यवाच ोहि वल्लभसाधूनां दरिद्राणां कुटुटुम्बिना दरिद्रदमञ्जसैव ददनप्रथमम् श्रीशिव उवाच पूजयन् पार्वतीवाक्यनिदमाह महेश्वरः उचिततं जगदनं सशीतजं सानुजनं रामं साञ्जनेय सहानुगनं परमन्यपरमानन्दनं वदक्ष्येहनं स्तोत्र नमुत्तममम् दरदनं शरददाननानां सरत्य सुलभकारकं योगरक्षेमकरणं सरत्ययं सरत्यमेव मम पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु नाशमेति दरिद्रता भूभवां शभवाम्भूरुचै भवति कल्पलतां शुभा प्रार्थयेतां यथा कामनं कामधेनुः दनदे दनदे दानशीले दयाकरे तदं प्रसीदमहेशानि यज तदं प्रार्थयनम्यहम् धरामरप्रिये पुण्ये धनन्ये दनपूजिते सुधनं धार्मिके दे। देहि ययमानाय सत्वरम्

पन्ने सर्वलक्षणलक्षिते शरचरन्द्रमुखे नीले नीलनीलजलोचने चरञ्चरीकचलमोचारौ श्रीहारिललालके मदत्ते भगवती मातरकलकण्टरलाम्

धनदेयजमानाय वरदे वरदा भव ब्रह्मण्यै ब्राह्मण्यै पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रता व्यादिशमनं सुदनप्रदम् श्रीकरे शङ्करे श्रीदे प्रसीदमयिकिङ्करे आर्वतिश प्रसादेना सुरेश चतिंकरे रितं। स्ध्धयाई पटिश्यंति पाटईश्यंति बगक्तिताहं। सहस्रमयुतं लक्षं धनालाभो भवेत्रुगं। धनादाया नमस्तुभ्यं निदि पत्माधि भवन्तु परप्रसादान् मे दहान्यादृशसम्पदः इति श्रीधनलक्ष्मीस्तोत्रम्